नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। विश्वविद्यालय अनुदान आयोगस्य अध्यक्षः सूचना दत्तवान्। CUET UG परीक्षायाः दिनाङ्कस्य परिवर्तनं न भविष्यति। भारतीय नौसेनायाः पराक्रमः 40 होराः अन्वेषणानन्तरं सामुद्रिकजलदस्यूनाम् आत्मसमर्पणम्। निर्वाचन आचरणविधेः प्रचलनकारणात् ओडिशायाः मुख्यमन्त्री अभियोगप्रकोष्ठस्य समासन्नः अभवत्। नागरिकता संशोधन अधिनियमस्य प्रभावः 18 पाकिस्तानी शरणार्थी भारतीय नागरिकता प्राप्तवन्तः। अरुणाचल प्रदेशे एवं सिक्किम राज्ये जून मासस्य 4 दिनाङ्क परिवर्ते 2 दिनाङ्के निर्वाचनफलस्य घोषणा भविष्यति। रूस देशे राष्ट्रपति निर्वाचनं पुनः पुटिन राष्ट्रपति भविष्यति। भुवनेश्वरे मोबस् यानेन सह द्विचक्रिकायानस्य दुर्घटना। बस् चालकः द्विचक्रिकाचालकं ताडयति स्म। गुजरात विश्वविद्यालये विदेशी छात्रान् आक्रमण घटना। हिंसा अपराधिनां कृते दृढकार्यानुष्ठानम् अभवत्। सिद्धू मूसेवाला प्रसिद्धगायकस्य माता 58 वर्षे पुनः एकस्य पुत्रसन्तानस्य माता अभवत्। प्रवर्तननिदेशालयस्य कार्यानुष्ठानं प्रधानमन्त्रिणः प्रशंसा। गत 10 वर्षे 1 लक्ष कोटितः अधिकसम्पत्तेः संरक्षणम् अभवत्। गजानं मार्ग अवरोधः। केन्दुझर जिल्लायां जोडागमनमार्गे गजानं मार्ग अवरोधः कारणात् 2 घण्टापर्यन्तं गमनागमनं बाधाप्राप्तम् अभवत्। इति वार्ताः। धन्यवादः। जयतु भारतं, जयतु संस्कृतम्।